श्रीमद् वाल्मीकि रामायणं युद्धकाण्डं षट्षष्टितमः सर्गः सलङ्गयित्वा प्राकारं गिरिकूटोपमो महान् निर्ययौ नगरार्तूर्णं कुम्भकर्णो महाबलः ननाद च महानादं समुद्रमभिव नादयन् विजयन्निव निर्घातान् विदमन्निव पर्वतान् तमवद्यं महवतायेन वरुणेन वा प्रेक्ष्य भीमाक्षमायान्तं वानरा विप्रदुद्रुवुः तांस्तु विप्रुद्रुव द्रुतान् दृष्ट्वा तांस्तु विप्रदृदान् दृष्ट्वा राजपुत्रोऽङ्गदोऽब्रवीत् नलं नीलं गवाक्षं च कुमुदं च महाबलम् आत्मनस्तानि विस्मृत्य वीर्यन्यभिजनानि च क्व गच्छत भयत्रस्था प्राकृतो प्राकृतो हरयो यथा साधु सौम्या निवद्धत्वं किं प्राणान् परिरक्षत नालं युद्धाय वैरक्षो महतीयं विभीषिकाम् महती मुत्तितामेनां राक्षसानां विभीषिकां विक्रमाद्विधय विदमिष्यामो निवर्तद्वं प्लवङ्गमः कृच्छ्रेणातुम समाश्वस्य सङ्गम्य च ततस्ततः वृक्षान् गृहीत्वा हरयः सम्प्रतस्थूरणाजिरे ते निवर्त्य तु संरब्धाः कुम्भकर्णं वनौकसः निर्जग्नुः परमक्रुद्धा समदा इव कुञ्जरा प्राशुभिर्गिरिशृङ्गैश्च शिलाभिश्च महाबलाः पादपैः पुष्पताग्रैश्च हन्यमानो न कम्पते तस्य गात्रेषु पतिता विद्यन्ते बहवः शिलाः पादपाः पुष्पिताग्राश्च भग्ना पेतुर्महीतले सोऽपि सैन्यानि संक्रुद्धो वानराणां महौजसां ममन्तः परमायत्तो वनान्यग्निरिवोर्तितः लोहितात्रास्तु बहवः शेरते वानरशभाः निरस्ताः पतिता भूमौ ताम्रपुष्पा इव द्रुमाः लङ्घयन्तः प्रदावन्तो वानरा नावलोकयन् केचित् समुद्रे पतिताः केचित् गगननास्थिताः वद्यमानस्तु ते वीरा राक्षसेन च लीलया सागरं येन ते तीर्णाः पता तेनैव दुद्रवुः ते स्थलानि तदा निम्नं विवर्णवदनाभयात् वृक्षा वृक्षान् समारूढा केचित् पर्वतमाश्रिताः ममञ्जुरर्नवे केचित् गुहा केचित् समाश्रिताः निपेतुः केचिदपरे केचिन्निवावप्तस्थिरे केचित् भूमौ निपतिता केचित् सुप्ता मृता इव तान् समीक्षाङ्गदो भगवान् भग्नान् वानरानिदमब्रवीत् तान् समीक्षाङ्गदो भग्नान् वानरानिदमब्रवीत् अवतिष्ठत युद्यामो निवर्तध्वं प्लवङ्गमाः भग्नानां वो न पश्यामि परिक्रम्य महीमिमां स्थानं सर्वे निवर्तध्वं किं प्राणान् गिरिरक्षत किं प्राणान् परिरक्षत स्थानं सर्वे निवर्तध्वं किं प्राणान् परिरक्षत निरायुधानां क्रमताम् असङ्गति पौरुषाः ताराह्युपहसिष्यन्ति स वै गातः सुजीवितां कुलेषु जाता सर्वेस्मिन् विस्तीर्णेषु महत्सु च क्व गच्छत भयत्रस्था प्राकृता हरयो यथा अनार्यः खलु यद्भीता त्यक्त्वा वीर्यं प्रदावत
विकत्तनानि वो यानि भवद्भिर्य जन संसदि तानि वक्वनुगा यातानि योदग्राणि हतानि च वीरो प्रवादा श्रूयन्ते यस्तु जीवति दिक्कृतः मार्ग सत्पुरुषै जुष्टः सेव्यतां त्यज्यतां भयम् क्षयामहेवा निहता पृथिव्यामलप अल्पजीविता प्राप्नुयामो ब्रह्मलोकं दुष्प्रापं च कुयोधिभिः अवाप्नुयाम कीर्तिं वा निहत्वा शत्रुमाहवे निहता वीरलोकस्य भोक्षयामो वसुद्वानराः न कुम्भकर्णकाकुत्स्थं दृष्ट्वा जीवन् गमिष्यति दीव्यमानभिवासाद्य पतङ्गोज्ज्वलनं यथा पलायनेन चोदृष्टा प्राणान् रक्षामहे वयम् एकेन बहवो भग्ना यशो नाशं गमिष्यति एवं ब्रुवाणं तं शूरम् अङ्गदं कनकाङ्गदम् द्रवमानस्ततो वाक्यम् ऊचुशूरविगर्हितम् कृतं नः कदनं घोरं कुम्भकर्णेन रक्षसा न स्थानकालो गच्छामो दयितं जीवितं हिनः एतावदुक्त्वा वचनं सर्वे ते बेजिरे दिशः भीमं भीमाक्षमायान्तं दृष्ट्वा वानरयूथपाः द्रवमाणास्तु ते वीर अङ्गदेन वलीमुखाः सान्त्वनैश्चानुमानैश्च ततः सर्वे निवर्तिताः सान्त्वनैश्चानुमानैश्च ततः सर्वे निवर्तिताः प्रहर्षमुपनीताश्च वालिपुत्रेण धीमता आज्ञाप्रतीक्षास्तत्तुश्च सर्वे वानरयूतपाः ऋषभशारभमैन्द्रधूम्न नीला धूम्रनीलाः कुमुद सुपे सुषेण गवाक्षरम्भतार विविधपनसा वायुपुत्रमुख्यास् त्वरिततराभिमुखं गणं प्रेयाताः इत्याशे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये युद्धकाण्डे षष्टितमः सर्गः।